ईपीजी पाठशालायां भवतां समेषां स्वागतं व्याहरामि। अहं पंकजकुमार व्यासः हरियाणा संस्कृत विद्यापीठ बघोलायां व्याकरण विभागे सहायकाचार्यरूपेण व्याकरणशास्त्रं पाठयामि। भवतां कृतेपि अत्र व्याकरणशास्त्रे तिङन्तप्रकरणम् इति पाठ्यक्रमे अन्तर्भूतः निर्दिष्टः। तदनुगुणं तिङन्तप्रकरणे 8 पाठाः अध्यापनीयाः। तत्र अयम् अन्तिमः पाठः भवति, 8मः पाठः। अस्य पाठस्य नाम भवति कर्मकर्तृ तिङ् प्रक्रिया लकारार्थ प्रक्रिया च। इतः प्राक् पूर्वस्मिन् पाठे भवद्भिः आत्मनेपद परस्मैपद अनन्तरं भावकर्म विषये विशिष्य ज्ञातमासीत्। आत्मनेपद परस्मैपद विषये यद्यपि तङानामात्मनेपदम् अनुदात्तञ्यतात्मनेपदम् इत्यादि सूत्रैः व्यवस्था पूर्वमेव उक्ता, तथापि यदा कश्चन उपसर्गः केनचित् धातुना युज्यते तदानीम् अर्थपरिवर्तनं तत्र जायते इति कारणात् कस्मिंश्चिदर्थे आत्मनेपदत्वं कस्मिंश्चिदर्थे परस्मैपदत्वं विधीयते। तत्र उदाहरणानि अपि अस्माभिः दृष्टानि। संगच्छन्ति इत्यादि उदाहरणानि। यद्यपि गमधातुः तत्र परस्मैपदे प्रयुज्यते, परन्तु सम इति उपसर्गः यदा आगच्छति तदानीं समोगमरिच्छिभ्याम् इति सूत्रेण आत्मनेपदविधानात् तत्र संगच्छते इति रूपं भवति संगतार्थे। एवं परस्मैपदं तावत् तस्य उदाहरणं दृष्टमासीत् व्याङ्परिभ्योरमः इति रमधातुः विषये। रमुक्रीडायाम् इति धातुः यद्यपि आत्मनेपदे वर्तते तथापि व्याङ्परिभ्योरमः इति सूत्रेण वि आङ् परि इति उपसर्गत्रयं यदा प्रयुज्यते तेन साकम् अनन्तरम् उपाच्य इति सूत्रेण उप इति उपसर्गः यदा आगच्छति तदानीं तावत् तत्र परस्मैपदप्रयोगः विधीयते। अनन्तरं भावकर्मविषये अपि अस्माभिः ज्ञातं। तत्र भावे कर्मणि च लकारः यद्यपि लक्कर्मणि च भावे चाकर्मकेभ्यः इति सूत्रेण विहितः, तथापि तत्र भावे यदा प्रयोगः क्रियते तदानीं विशेषः कः भवति, एवं कर्मणि प्रयोगः भवति तदानीं प्रक्रियायां विशेषः कः भवति इति सूचयितुमेव भावकर्मप्रक्रिया पुनः पृथक्तया अत्र निविष्टा भट्टोजीदीक्षितेन। एवं तत्र भावो नाम धात्वर्थः इत्युक्तम्। एवञ्च धात्वर्थमात्र विवक्षायां यदा व्यापारमात्रं सूच्यते क्रिया द्वारा नाम धातुना क्रिया उच्यते, एवञ्च क्रियामात्र विवक्षा भावो यदा विवक्षते तस्मिन् समये तस्मिन् अर्थे भावे प्रयोगः क्रियते। अत्र पुरुषवचनव्यवस्था च नोच्यते। अस्मच्युच्मत् शब्दानां तत्र योगः नास्ति इति कारणात् तेन गम्यते इत्यादि स्थलेषु कर्तरि एकवचनं तृतीया च भवति। भावः सूच्यते इति कारणात् तत्र पुनः प्रयोगः धातोः प्रत्ययान्तरस्य नास्ति, एकवचने एव प्रयोगः उत्सर्गतः सिद्ध्यति। कर्मणि तु कर्मणः उक्तत्वात् कर्मणः अनुसारेण तत्र पुरुषवचनव्यवस्था सिद्ध्यति इति कारणात् मया त्वं दृश्यसे, मया ग्रन्थः पठितः, ग्रन्थाः पठिताः, ग्रामः गम्यते। अनया रीत्या तत्र अस्माभिः प्रयोगाः क्रियन्ते। कृदन्तस्थलेष्वपि पुस्तकं पठितं, शाला गता, अनया रीत्या तत्र लिङ्गपरिवर्तनमपि तत्र तत्र जायते, ग्रामः गतः इत्यादि स्थलेषु। एवञ्च परस्मैपद आत्मनेपद भावकर्म विषये च भवद्भिः पूर्वस्मिन् पाठे ज्ञातम्। अस्मिन् पाठे कर्मकर्तृविषये लकारार्थविषये च ज्ञास्यन्ति। तत्र कर्मकर्तृ इत्युक्ते किम् इत्युक्ते कर्मणः एव यदा कर्तृत्वेन विवक्षा भवति तदानीं तावत् कर्मकर्तृप्रयोगः भवति। असिच्छिनत्ति इत्यादि स्थलेषु। एवं एधाः पचन्ति, काष्ठानि पचन्ति, एते सर्वेपि प्रयोगाः विशिष्य अस्मिन् प्रकरणे कथं सिद्ध्यन्ति इति सूच्यते। एते सर्वेपि विषयाः अत्र वक्ष्यन्ते क्रमेण। एवं लकारार्थविषयेपि यद्यपि लकारार्थाः दशलकाराः भवन्ति, तेषां ये ये अर्थाः वर्तन्ते तत्तत्सूत्रेण तत्र प्रकरणे भुवादिप्रकरणे एव भवतां कृते उक्ताः। तथापि तत्र लकाराः ये उक्ताः ते केषुचिदर्थेषु विशिष्य भवन्ति, केषुचिदर्थेषु विशिष्य त एव लकाराः भवन्ति इति वक्तुं लकारार्थप्रकरणं पृथक्तया अत्र कौमुद्यां तत्र निक्षिप्तमस्ति भट्टोजीदीक्षितेन। अनया रीत्या अस्मिन् पाठे
कर्मकर्तृप्रयोगाः केदारः लुनाति स्वयमेव, काष्ठानि पचन्ति स्थाली पचति इत्यादि प्रयोगाः कथं भवन्ति इत्येतत् सर्वम् अनन्तरं लकारार्थप्रक्रियायां ये विशेषाः तेषां विषये च भवन्तः विस्तरेण अत्र ज्ञास्यन्ति। अधुना पाठस्य विस्तारं कुर्मः। तत्र धातोः फलव्यापारौ अर्थः पचति इत्यादि क्रियाशब्देषु आश्रितक्रमरूपव्यापाराः नाना वर्तन्ते, किन्तु तेषामेकबुद्धिविषयत्वात् न पचादिशब्दस्य नानार्थत्वव्यवहारः इति। तत्क्रियानिष्पादकत्वं साधनमात्रस्य वर्तते, नैकस्य कर्तुः देवदत्तादेः। तदुक्तं पचधातुः फूत्कार अधस्संतापन ज्वलनधारण विक्लृति भवनादि व्यापारेषु शक्तः। पचति शब्दः मुख्यकर्तुः व्यापारे प्रसिद्धः, यथा देवदत्तः पचति इत्युक्ते देवदत्तस्य फूत्कारानुकूल व्यापारः इत्यर्थः लभ्यते। यदा तत्तद् व्यापाराणां विशिष्य विवक्षा वर्तते तदा तत्तत् साधनानां तस्मिन् तस्मिन् व्यापारे स्वातन्त्र्यात् तत् कर्तृत्वेन व्यवहृतं भवति इति। यथा स्थाली पचति इति, स्थाल्याः तत्र धारणक्रिया कर्त्र्यः तद्यत्र एव पचधातुना कथ्यते। काष्ठानि पचन्ति, अत्र काष्ठानि ज्वलनरूपे व्यापारे स्वतन्त्रयुतानि वर्तन्ते, अतः पचधातुना ज्वलनरूपे व्यापारे कथ्यमाने काष्ठानाम् अतिशुष्कतया फूत्कारत्वादि पुरुषयत्नं विनैव ज्वलनशीलानि वर्तन्ते इति कथ्यमाने काष्ठानां कर्तृसंज्ञा तत्क्रियायां तस्य स्वातन्त्र्यात् एतादृशविवक्षायां प्रमाणं वर्तते। तदुक्तं महाभाष्ये स्थालीस्थे यत्ने पचिना कथ्यमाने स्थाली स्वतंत्रा इत्यादिना वाक्येन तत्र उपदर्शितं कारके इति सूत्रे। एवं यदा सौकर्यातिशयं द्योतयितुं कर्तुः व्यापारस्य विवक्षामकृत्वा तदा कारकान्तराणां कर्तृविवक्षा वर्तते, तदा तत्तत् कारकमपि कर्तृसंज्ञां लभते इति सिद्धं। तत्र स्वस्वव्यापारे स्वातन्त्र्यस्य विवक्षणात् तेन तेषां करणत्वादिविशिष्टं कर्तृत्वं भवति। अत्र विवक्षा इव कारणं भवति इति कारणात् विवक्षातः कारकाणि भवन्ति इत्यपि प्रवादः। संप्रदान अपादानयोः तादृशविवक्षा न वर्तते, तादृशशिष्टप्रयोग अदर्शनात्। एवञ्च करणकारकस्य कर्तृत्वेन विवक्षायाम् उदाहरणं भवति साध्वसि छिनत्ति इत्यादि। अत्र करणकारकगतस्य व्यापारस्य यत्नस्य कर्तृत्वेन विवक्षा वर्तते, अतः अयं प्रयोगः साधु असि छिनत्ति। पुरुषः असिना छिनत्ति इति वाक्यं तत्र पुरुषनिष्ठाप्रयत्नः आघातादि छेदनक्रियोत्तरप्रयत्नेन विवक्षितः। यदा तु करणभूतस्य असेः शक्तिः विशिष्य विवक्षिता तदा पुरुषकृत प्रयत्नः विशेषमाघातादिकं विनैव स्वतेक्ष्ण्यात् स्वयमेव असिः छेदनं करोति इत्यर्थस्य विवक्षा कृता। तदा तु करणगतव्यापारस्य आख्यातवाच्यतया करणस्यैव कर्तृत्वम् अस्मिन्नर्थे वाक्यमिदं प्रयुज्यते असिच्छिनत्ति इति। अधिकरणकारकस्य कर्तृत्वेन विवक्षायाम् उदाहरणं स्थाली पचति। अत्र अधिकरणगतस्य व्यापारस्य कर्तृत्वेन विवक्षा कृता वर्तते। तदुक्तं महाभाष्ये स्थालीस्थे यत्ने पचिना कथ्यमाने स्थाली स्वतंत्रा तेन स्थाली पचति इति प्रयोगः। देवदत्तः स्थाल्यां पचति इति वाक्यं यद्यपि अत्र देवदत्तः स्थाल्यादिभिः कारकैः तण्डुलेषु विक्लृतिं निष्पादयति, तदर्थः यदा स्थाली एव तद्गुणवैशिष्ट्यात् स्वयं धारणमेव व्यापारं कुर्वती तण्डुलेषु विक्लृतिं जनयति, तदा देवदत्तगतव्यापारस्य तत्र अविवक्षा वर्तते। एवञ्च कर्तृत्वेन रूपेण विवक्षां तत्तत् देवदत्तव्यापारस्य अकृत्वा स्थालिगतस्य यत्नस्यैव तण्डुलधारणरूपस्य पचधात्वर्थत्वेन विवक्षायां वाक्यमिदं प्रयुज्यते स्थाली पचति इति। एवं कर्मणः कर्तृत्वेन विवक्षायां ये विशेषाः सन्ति तान् विशेषान् इदानीं परिशीलयामः। यदा कर्मगत यत्नः धात्वर्थत्वेन विवक्षितः तदा कर्मणः तस्मिन् व्यापारे स्वातन्त्र्यात् स्वतन्त्रः कर्ता इति सूत्रेण तस्यैव कर्तृसंज्ञा भवति। तदा कर्तरि अर्थे एव लकारः। कर्मणः कर्तृत्वविवक्षायां तु पूर्वं ये धातवः सकर्मकाः वर्तन्ते तेषां सर्वेषामपि अकर्मकत्वम् एव। यत्र कर्मत्वेन रूपेण कर्मणः विवक्षा वर्तते तत्र तत्सहितस्य क्रियावाचिनः धातोः सकर्मकत्वम्। इदानीं तु कर्मणः कर्तृत्वेन रूपेण विवक्षा वर्तते, अतः कर्मणा सहितत्वाभावात् समेषामपि सकर्मकधातूनाम् अकर्मकत्वमेव। अतः कर्मगत यत्नस्य धात्वर्थतया विवक्षायां तस्य धातोः कर्तृर्थे भावार्थे वा प्रयोगः भवति, न तु कर्मण्यर्थे। तेन ततः उत्पद्यमानाः लकाराः अपि कर्तरि भावे च भवन्ति। भावे अर्थे लकारस्य प्रयोगे उदाहरणं भवति पच्यते ओदनेन भिद्यते काष्ठेन इति।
अत्र पच्यते इत्यस्य पाकः अर्थः ओदनकर्तृकः पाकः इति बोधः। तथैव भिद्यते भेदनम् इत्यर्थः काष्ठकर्तृकं भेदनम् इत्यर्थः। कर्तरि अर्थे लकारस्य प्रयोगे विशेषः वर्तते। कर्मवत् कर्मणा तुल्यक्रिया इति सूत्रवशात् तस्य अयमर्थः। सूत्रमिदम् अतिदेशसूत्रं, तत्रापि कार्यातिदेश एव लाघवात्। अतिदेशो नाम अन्यत्र विद्यमानस्य धर्मस्य अन्यत्र परिप्रापणम् आरोपणम् इत्यर्थः। अयमतिदेशः बहुविधः, तत्रापि कार्यातिदेशः कार्यस्य विधेः अतिदेशः अन्यस्य विधिः अन्यत्र आरोप्यते इति। पदत्रयमिदं सूत्रं। तुल्या क्रिया यस्य सः तुल्यक्रियः अन्यपदार्थस्तु कर्तरिषप् इति सूत्रात् अनुवृत्तः कर्तरि इति शब्दः स एव प्रथमान्ततया विपरिणतो भवति। तेन कर्मणा तुल्यक्रियः कर्ता कर्मवद् भवति इत्यर्थः सम्पद्यते। तत्र च कर्मणा कारकेण क्रियायाः तुल्यत्व असंभवात् कर्मशब्दस्य मञ्चाः क्रोशन्ति इत्यादौ मञ्चस्थे शक्तिः अङ्गीक्रियते। तथा कर्मस्थे शक्तिः अङ्गीकर्तव्या। कर्मस्थया क्रियया तुल्यक्रियः कर्ता कर्मवद् भवति इति सूत्रार्थः। पचधातोः कर्म तण्डुलानि, तत्र कर्मणि वर्तमाना क्रिया विक्लित्ति भवनं सैव इदानीं धात्वर्थव्यापारत्वेन विवक्षिता इति कर्मणः कर्तृत्वं। तादृक्कर्ता कर्मवद् भवति। अतस्मिन् प्रयुक्तः तच्छब्दः विनापि वतिं तदर्थं गमयति इति तदर्थात् इति न्यायात् अगां प्रति गौरिति आह्वानं गोसममेव इति व्यक्तिं बोधयति। तथैव कर्ता कर्म भवति इत्युक्ते कर्तुः कर्मव्यवहाराभावात् कर्मवद् इत्यर्थः लभ्यते। अतः सूत्रे कर्मवत् इति पदे वत् इत्यस्य ग्रहणम् अनपेक्षितं। तत् क्रियमाणम् अतिदेश एव अयं न तु संज्ञादिविधिरिति सूचयति। तदभावे कर्तुः कर्मसंज्ञा इत्याद्यपि अर्थः स्यात्। तथैव कर्मणा इति पदाभावे करणादिगतव्यापारस्यापि कर्तृत्वेन विवक्षायाम् असिच्छिनत्ति इत्यादौ कर्मोद्भावः स्यात्। अयं कर्मस्थक्रियाणामेव व्यवस्था अनेन उच्यते, न तु कर्तृस्थक्रियाणां। कर्मस्थक्रिया कर्मणि क्रियायाः फलविशेषः दृश्यते। यथा तण्डुलेषु मार्दवरूपः विशेषः, काष्ठेषु द्विधा भवनरूपः। यत्र तु गमनादिक्रियासु ग्रामे गते अगते वा कोऽपि विशेषः न लक्ष्यते तत्र न कर्मवद्भावः। ताः क्रियाः कर्तृस्थक्रिया एव। तत्र कर्मगतव्यापारस्य धात्वर्थत्वेन विवक्षायामपि न कर्मवद्भावः। यदा उदाहरणम् अधिगच्छति शास्त्रार्थ स्मरति श्रद्दधाति च यत्कृपालेश तत्तस्मै नमोस्तु गुरवे सदा इति। अयं प्रसिद्धः गुरुनमस्कारविधायकः श्लोकः। यस्य कृपालेशमात्रेण समोऽपि शास्त्रार्थः स्वयमेव अधिगच्छति स्मरति श्रद्दधाति च तस्य गुरोः सततं मम नमस्कारः अस्तु इत्यर्थः। अयं कर्मकर्तृप्रयोगः, किन्तु अत्र कर्मवद्भावाभावः स्पष्ट एव। कर्मणः एव कर्तृत्वात् तस्य अभिहितत्वाच्च प्रथमैव। एवं कर्तृस्थक्रियाणां विषये इयं व्यवस्था न भवति इति ज्ञातम्। अर्थस्य निश्चयज्ञानकर्मीभूतस्य कर्तृत्वविवक्षायां ज्ञानस्य कर्तृत्वेन कर्मस्थक्रिया स्वेव कर्मवद्भावः इत्युक्तत्वात् अनुव्यवपूर्वकस्य शोधातोः ज्ञानार्थकतया कर्मकर्तप्रयोगे कर्मवद्भावः न भवति इत्यतः अनुव्यवस्यमान इति प्रयोगः कथमिति प्रश्नः अत्र उदेति। एवञ्च अत्र कर्मणि प्रयोगः इति तु न चिन्तनीयं। कर्मणि प्रयोगे सति अनुव्यवसीयमानः इति स्यात्। अतः अनुव्यवस्यमान इत्यत्र न यग् आत्मनेपदे वर्तेते, किन्तु ताच्छिल्यादौ अर्थे ताच्छिल्यवचनशक्तिषु चानश् इति सूत्रेण चानश् प्रत्यये कृते तस्य शित्वात् सार्वधातुकसंज्ञायां शपं बाधित्वा धातोः द्वित्वादित्वात् षन् प्रत्यये कृते ओतः शनि इति सूत्रेण ओकारस्य लोपे अनुव्यवस्यमान इति रूपम् इति समाधानमत्र। पच्यते ओदनः इत्यादि कर्मस्थक्रियायां कर्मवद्भावप्रयोजनानि कानि इति पश्यामः। कर्मवत् इत्यस्य तत्र तस्यैव इति सूत्रेण सप्तम्यर्थे उपमाने वतिप्रत्ययः कार्यातिदेशश्च। तेन कर्मणीव कार्याणि भवन्ति इत्यर्थः लभ्यते। कर्मणि प्रयोगे यथा यक् प्रत्ययः आत्मनेपदं चिण्वद्भावेन इट् च भवति तथा अत्रापि तथा विवेकः। एवञ्च पच्यते ओदनः भिद्यते काष्ठम् इत्यादि प्रयोगाः यगात्मनेपदयोः उदाहरणानि वर्तन्ते। अत्र प्रक्रिया कथमिति जानीमः, अधुना पश्यामः। विक्लत्तिभवनम् इत्यर्थे वर्तमानात् डुपजष्पाके इत्यस्मात् धातोः कर्मवत्कर्मणा तुल्यक्रियः इति सूत्रेण भावकर्मणोः इति सूत्रविहितार्थ आत्मनेपद संज्ञायां वर्तमाने लट् इति सूत्रेण लट्लकारे तिप्तस्थि सिप्तस्थमिव्वस्मद् इत्यादि सूत्रेण
तप्रत्यये कर्मवत्कर्मणा इत्यादि सूत्रेणैव यग्विकरणप्रत्यये अनुबन्धलोपे च कृते पच् य ते इति स्थिते टितात्मनेपदानां टेरे इति सूत्रेण आत्मनेपदप्रत्ययस्य त इत्यस्य टेः टिभागस्य अकारस्य एकारे कृते पच्यते इति रूपं। तथैव द्विधाभवनरूप यत्नविवक्षायां वर्तमानात् भिदिर्धातोः कर्मवत्कर्मणा तुल्यक्रिया इति सूत्रेण भावकर्मणोः इति सूत्रविहित कर्मार्थक आत्मनेपदसंज्ञायां वर्तमाने लट् इति सूत्रेण लट्लकारे तिप्तस्जीसिप्तस्थ इत्यादि सूत्रेण तप्रत्यये कर्मवत्कर्मणा इत्यादि सूत्रेणैव कर्मण्यर्थविहित यग्विकरणप्रत्यये अनुबन्धलोपे च कृते भिद् य ते त इति स्थिते टितात्मनेपदानां टेरे इति सूत्रेण आत्मनेपदप्रत्ययस्य त इत्यस्य टेः टिभागस्य अकारस्य एकारे कृते भिद्यते इति रूपं सिद्ध्यति। अनन्तरं चिण् इत्युक्ते चिण्वद्भावस्य उदाहरणं। तत्र चिण्वद्भावः स्यसिच् सियुट्ताशिषु भावकर्मणोरुपदेशे अध्यनग्रहदशां वा चिण्वदिच्च इति सूत्रेण विधीयते। उपदेशे यो अच् तदन्तानां हन् ग्रह दृशधातूनां च चिण् प्रत्यये परे यथा अंगकार्यं भवति तथा स्यसिच् स्यूट् तास् प्रत्ययेषु परेष्वपि अंगकार्यं विकल्पेन भवति भावकर्मणोः अर्थयोः। चिणि प्रत्यये उदाहरणं भवति अपाचि अभाजि इति। विक्लित्ति भवनम् इत्यर्थे वर्तमानात् डुपचष्पाके इत्यस्मात् धातोः कर्मवत्कर्मणा तुल्यक्रियः इति सूत्रेण भावकर्मणोः इति सूत्रविहित कर्मार्थकानाम् आत्मनेपदसंज्ञायां लुङ् इति सूत्रेण लुङ्लकारे लुङ् लङ्षु अडुदात्तः इति सूत्रेण अडागमे तिप्तज्झि इत्यादि सूत्रेण तप्रत्यये चिलिलुङ्गि इति सूत्रेण चिलिविकरणप्रत्यये कृते तस्य स्थाने अस्मादेव अतिदेशात् भावकर्मणोः अर्थयोः विहितः चिण् अत्रापि वर्तते। तस्मिन् कृते अनुबन्धलोपे च अपच् ईत इति स्थिते चिणोलुक् इति सूत्रेण चिण् प्रत्ययात् परस्य तशब्दस्य लुकि अपच् ई इति जाते चिण् प्रत्ययस्य णित्वा ततोपधाय इति सूत्रेण उपधावृद्धौ अपाचि इति रूपं सिद्ध्यति। अजन्तेभ्यः हन् गृह दृशधातुभ्यः परे ये सियुक्तासिषु इत्यादि रीत्या ये विकरणप्रत्ययाः उक्ताः तेषां यः इडागमः सः चिण्वद्भवति। चिण् प्रत्यये परे यथा अंगकार्यं भवति तथैव स्य सियुट् सिच् तास् प्रत्ययेषु परेष्वपि भवति यथा घानिता घानिष्यते इत्यादि। अत्रापि पूर्ववदेव चिण् प्रत्यये निमित्तका वृद्धिः तथैव होहन्त्येषु इति सूत्रेण हकारस्य कुत्वं च भवति। भावे प्रयोगेऽपि कर्तुः अनभिधानात् तृतीयैव इत्युक्तम्। भावे कर्मणः कर्तृत्वविवक्षायामपि कर्मस्थक्रियायां विषये कर्मवद्भावातिदेशात् कर्मणि द्वितीया इति सूत्रेण द्वितीया विभक्तिः प्राप्नोति इति न वक्तव्यं। यत्र लकारेण कर्ता उच्यते तत्रैव कर्मवत्कर्मणा तुल्यक्रियः इति सूत्रस्य प्रवृत्तेः सूचितत्वात्। अतएव कृत्यक्तखलर्थकप्रत्ययानां कर्मकर्तृप्रयोग एव नास्ति, भावे एव प्रयोगः। यथा उदाहरणं तत्र भेत्तव्यं कुशलेन इत्यादि। अयञ्च कर्मवद्भावः दर्शनान्तरीयैरपि बहुधा व्याख्यातः व्याकरणशास्त्रे प्रयोगवैचित्र्यसूचकः इति अत्यन्तं प्रसिद्धः। कर्मवद्भावप्रवृत्तौ केचन नियमाः कृताः वर्तन्ते। दुह स्नु नम् इति त्रयाणां धातूनां कर्मवद्भावे सत्यपि यक्चिण् प्रत्ययो तु न भवतः। न दुह स्नु नम् इति त्रयाणां धातूनां कर्मवद्भावे सत्यपि यक्चिण् प्रत्ययो तु न भवतः। न दुह स्नु नमां यक्षिणौ इति सूत्रवशात्। अचः कर्मकर्तरि अजन्तात् परस्य चिलिप्रत्ययस्य चिणादेशः विकल्पेन भवति। अकारी अकृत इति रूपम्। एवं रूपेण बहुविधनियमाः भगवता पाणिनिना कर्मवद्भावविषये कृताः। एतावता कर्मकर्तृप्रक्रियायाः विषये भवतां कृते परिचयः कारितः। अधुना लकारार्थानां परिचयः कार्यते। तत्र दशलकाराणाम् अर्थाः आदौ उक्ता एव, तेषां केषुचित् अर्थविशेषेषु अपि प्रयोगः भगवता पाणिनिना सूचितः। तदत्र संक्षेपेण उच्यते। लृट् लकारः, तत्र लृट् लकारे अभिज्ञावचने लृट् इति सूत्रमस्ति। अभिज्ञा नाम स्मृतिः, सा उच्यते बोध्यते अनेन इत्यर्थे लुट् प्रत्यये कृते अभिज्ञावचनशब्दः निष्पद्यते। तदर्थवाचके उपपदे धातोः लृट् लकारः भवति इत्यर्थः। उदाहरणं स्मरसि कृष्ण वयं गोकुले वत्स्यामः इति अभिज्ञावचने लृट् इत्यस्य उदाहरणं। स्मरसि इति अभिज्ञावाची शब्दः तस्मिन् उपपदे धातोः लृट् लकारः भवति। भूते इत्यधिकारे सूत्रस्य पठितत्वात् अस्य लृट् लकारस्यापि भूतकाल एव अर्थः। वत्स्यामः नाम अवसाम् इत्यर्थः। ततः सूत्रमस्ति न यदि इति। यच्छब्दयोगे अभिज्ञावाचके उपपदेपि धातोः लृट् न भवति। उदाहरणम् अभिजानासि कृष्ण यद्वने अभुञ्ज्महि
भूते विशिष्य विहितस्य लृट् लकारस्य निषेधात् उत्सर्गः लुङ्लकार एव अत्र प्रयुक्तः इति। अनन्तरं विभाषा साकाङ्क्षे इति सूत्रं तत्र अभिज्ञावचने उपपदे धातोः लृट् विकल्पेन भवति धात्वर्थः लक्ष्यलक्षणभावेन साकाङ्क्षश्चेत्। उदाहरणं स्मरसि कृष्ण वने वत्स्यामः तत्र गाश्चारयिष्यामः। अत्र वासो लक्षणं गोचारणं लक्ष्यं। लक्षणं प्रसिद्धत्वात् ज्ञापकम् इत्यर्थः। लक्ष्यं तु शीघ्रं बुद्धौ नोपस्थितम् इति कृत्वा ज्ञाप्यम् इत्यर्थः। यच्छब्दयोगे यः निषेधः उक्तः सोऽपि अनेन बाध्यते। स्मरसि कृष्ण यद्वने वत्स्यामः तत्र गाश्चारयिष्यामः इत्युदाहरणम्। अत्र विकल्पतया पक्षे लङ्लकारोऽपि भवति। क्षिप्रवचने लृट् इति तत्र क्षिप्रपर्याये उपपदे धातोः लृट् लकारः भवति। वृष्टिः चेत् क्षिप्रम् आशु त्वरितं वा यास्यति इत्याद्युदाहरणम्। अनन्तरं लिट्लकार विषये विशेषः उच्यते। तत्र लिट्लकारे सुप्तोऽहं किल विललाप बहु जगदपुरस्तात् तस्य मत्ता किलाहम् इत्यादौ परोक्षे लिट् इति सूत्रात् लिट्लकारः सः कथम् इति प्रश्नः अत्र वर्तते। अहमर्थस्य परोक्षत्वाभावात् प्रत्यक्षविषयत्वाच्च लिट्लकार उत्तमपुरुषे एकवचनं कथम् इति अत्र प्रश्नस्य आशयः। तत्र समाधानम् उच्यते चित्तविक्षेपादिना पारोक्ष्यं तत्रापि वक्तुं शक्यं। यथा सुप्तोऽहं किल विललाप सुप्तः अहं विललाप तदा चित्तस्य स्वायत्तत्वाभावात् स्वप्रदृश्यादिभिः सा क्रिया प्रावर्तत इति। सुप्तत्वात् चित्तविक्षेपः ततः पारोक्ष्यं तस्मात् लिट्लकारप्रयोगः बहुजगदपुरस्तात् तस्य मत्ता किलाहम् इत्यत्र मत्तत्वात् तस्य पुरस्तादहं बहुजगद इत्यन्वयः। अत्र चित्तविक्षेपः उन्मादः स्पष्ट एव। तस्मादत्र अहम् इत्यनेन साकमपि लिट्लकारप्रयोगः सङ्गच्छते एव। अनन्तरं सूत्रमस्ति अत्यन्तापह्नवे लिड् वक्तव्यः। अपरोक्षेपि भूत अनद्यतने क्वचिदर्थविशेषे लिट्लकारः वार्तिककारेण सूचितः। अत्यन्त अपह्नुति इति अपह्नुति नाम अपलापः। अत्यन्तापह्नुतौ अर्थे वाच्ये धातोः लिट् वक्तव्य इति वार्तिककारस्य आशयः। अत्र उदाहरणं कलिङ्गेषु अवात्सीः नाहं कलिङ्गां जगामः। कलिङ्गो नाम निषिद्धो देशः। नाहं कलिङ्गां जगाम इति कलिङ्गो नाम निषिद्धो देशः। अंगवंगकलिंगदेशेषु सौराष्ट्रमगधेषु च तीर्थयात्रां विना गत्वा पुनः संस्कारमर्हति इति स्मृतिवचनात्। नाम तद्देशं त्वया गतं चिरं स्थितमिति केनचित् एवं कश्चित् पृष्टः सन्नेव समाहितवान् नाहं कलिंगां जगाम इति। न केवलम् अनवस्थानस्यैव निषेधः तद्धेतुभूतस्य गमनस्यापि निषेधः वर्तते। अतः अत्र अपह्नुति वर्तते। यदा तु कलिङ्गेष्वगम इत्युक्तः सन् गमनम् एव अपलपति न तत् अत्यन्तापन्नव इति लङ्गेव तत्र भवति न कलिङ्गेषु अगच्छमिति। अनन्तरं लङ्लकारविषये विशेषः उच्यते शश्वतोर्लङ्च अनयोः उपपदयोः लिट् विषये लङ्लकारः भवति लिट् च भवति। यथा ह अकरोच्चकार वा शश्वत् अकरोच्चकार वा इति। अनन्तरं प्रश्ने चासन्नकाले प्रष्टव्यः प्रश्नः इति। आसन्नकाले पृच्छमाने अर्थे लिट् विशेषे लङ्लिटौ स्तः अगच्छत् किं जगाम किम् इति प्रयोक्तृदृष्टिपथम् अतिक्रान्तत्वम् अनासन्नकालत्वम् इति। अनन्तरं लट्लकारे विशेषः लटस्मे इति। लिट्लकारार्थे लट् भवति स्म इत्यस्य योगे एव। युधिष्ठिर इयाज यजति स्म इति। अपरोक्षे च भूत अनद्यतने अर्थे लट्लकारः भवति स्म योगे। यथा एवं पिता ब्रवीति स्म ननौ पृष्ठप्रतिवचने इति अन्यत् सूत्रं। तत्र पृष्ठं प्रश्नः इति तस्य प्रतिवचनं समाधानम् इति। एवं तस्मिन् उपपदे भूतसामान्ये धातोः लट् भवति। उदाहरणम् अकार्षिः किं ननु करोमि भोः नन्वोर्विभाषा। न शब्दे नुशब्दे च उपपदे धातोः लट् विकल्पेन भवति। उदाहरणं वर्तते अकार्षिः किं न करोमि नाकार्षम् अहं नु करोमि अहं न्वकार्षम् इति। अनन्तरं पुरी लुङ् चास्मे इति लुङ् विषये पुरा शब्दयोगे भूत अनद्यतने विभाषा लुङ् लट् च न तु स्मयोगे। उदाहरणम् अवात्सुः अवसत् वसन्तीह पुरा छात्रा इति वा यावत् पुरा निपातयोर्लट् इति।
भविष्यदर्थे यावत् पुरा इति निपातयोः योगे लट् भवति। उदाहरणं यावत् भुङ्क्ते पुरा भुङ्क्ते एतौ निपातौ निश्चयं द्योतयतः। अनन्तरं विभाषा कदा कर्ह्योः इति। भविष्यदर्थे कदा कर्हि इति निपातयोः योगे लट् भवति। यथा उदाहरणमत्र कदा कर्हि वा भुङ्क्ते भोक्ष्यते भोक्ता इति वा। अनन्तरं सूत्रमस्ति किं वृत्ते लीप्सायां। किं वृत्ते लिप्सायाम् इति सूत्रेण भविष्यदर्थे धातोः लट् भवति किं शब्देन विहिते प्रश्ने। उदाहरणं कं कतरं कतमं वा भोजयसि भोजयिष्यसि भोजयितासि वा इति। अनन्तरं लोडर्थलक्षणे च लोडर्थः प्रैषादिः तस्मिन्नर्थे वर्तमानात् धातोः भविष्यति लट्लकारः विकल्पेन भवति। उदाहरणं कृष्णश्चेत् भुङ्क्ते त्वं गाश्चारय। पक्षे कृष्णश्चेत् भोक्ता भोक्ष्यते त्वं गाश्चारय इत्यादि उदाहरणानि अत्र। अनन्तरं वर्तमानसामीप्ये वर्तमानवद्वा इति सूत्रं समीपमेव सामीप्यं वर्तमानसमीपे भूते भविष्यति वा लट् भवति। उदाहरणं कदा आगतोऽसि अयमागमम् अयमागच्छामि इदानीमेव आगतवान् इत्यर्थः। कदा गमिष्यसि एष गच्छामि गमिष्यामि इति वा इदानीमेव गमिष्यामि इत्यर्थः। आशंसावचने लिङ् आशंसा वाचिनी उपपदे भविष्यदर्थे लिङ् भवति। आशंसा नाम प्राप्ति इच्छायाः भूतेः असंभवात् भविष्यदर्थे इति लभ्यते। उदाहरणं तत्र गुरुश्चेद् उपेयात् आशंसे अधीयीय गुरुरुपेयाच्चेत् क्षिप्रमधीयीय इत्याशंसा इत्यन्वयः। अनन्तरं गर्हायां लडपि जात्वोः अपि जातु इत्यनयोः योगे लट् भवति गर्हायाम् अर्थे। अपि जायां त्यजसि जातु गणिकामाधत्से गर्हितमेतत्। अयं विषयः कालत्रयेऽपि गर्हित एव भवति। किं वृत्ते लिङ् लृटौ इति सूत्रेण किं शब्देन यत्र प्रश्नः कृतः तत्र गर्हिते अर्थे धातोः लिङ् लृटौ भवतः। उदाहरणं कः कतरः कतमो वा हरिं निन्देत् निन्दिष्यति इति वा। अनन्तरम् अनवक्लप्तमर्षयोः किं वृत्तेऽपि इति सूत्रं तत्र अनवक्लप्तौ नाम असंभावना अमर्षा नाम अक्षमा तत्पर्याय योगे किं शब्देन कृते प्रश्ने धातोः लिङ् लृटौ भवतः। उदाहरणं न संभावयामि नमर्षये वा भवान् हरिं निन्देत् निन्दिष्यति इति वा। अनन्तरं सूत्रमस्ति किङ्कालास्त्यर्थेषु लृट् इति। अनवक्लप्ति अमर्षगर्हार्थके उपपदे अस्त्यर्था अस्ति भवति विद्यति इत्यादि क्रियावाचकाः यदा उपपदं किं किल इति समुदायः क्रोधद्योतकः उपपदश्चेत् वा एतेषां धातूनां लृट् भवति। यथा उदाहरणं न श्रद्धते नमर्षये त्वं शूद्रान्न भोक्ष्यसे अस्ति भवति विद्यते वा शूद्रीं गमिष्यसि इति। जातु यदोर्लिङ् जातु यद्यदा यदि इति निपातेषु उपपदेषु धातोः लिङ् भवति पूर्वोक्तेषु एव अर्थेषु। यथा जातु यद्यदा यदि वा त्वादृशो हरिं निन्देत् नावकल्पयामि नमर्षयामि। हेतु हेतुमतोर्लिङ् इति सूत्रं तत्र हेतु हेतुमद्भावे अर्थे धातोः लिङ् भवति लृट् च भवति। कृष्णं नमेच्छेत् सुखं यायात् कृष्णनतिः सुखप्राप्तौ हेतुः इति वाक्यार्थः। कृष्णं नंस्यति चेत् सुखं यास्यति इत्यर्थः। एवमेव प्रैषार्थे विद्यर्थे अतिसर्ग कामचार अनुज्ञा प्राप्तकाले अधीष्टे अर्हे शक्नोत्यर्थे च लिङ् लकारः भवति। अनन्तरं सूत्रमस्ति धातुसम्बन्धे प्रत्ययाः। धातुशब्दः धात्वर्थे शक्तः धात्वोः सम्बन्धः धातुसम्बन्धः इति विग्रहः। धात्वर्थसम्बन्धे वाच्ये यस्मिन् यस्मिन् काले प्रत्ययाः उक्ताः ते अन्यत्रापि भवन्ति। तिङ्वाच्यक्रियायाः प्राधान्यानुरोधात् गुणभूतक्रियावाचिभ्यः प्रत्ययाः यथा वसन् ददर्श इत्यादि। गुणक्रिया कृदन्तेन वसन् शब्देन उच्यमाना अत्र शत्रुप्रत्ययः वर्तमानकाले उक्तोपि प्रधानक्रियानुरोधेन भूतकाले एव भवति इति तदर्थः। अतीतवासकर्तृकं दर्शनम् इत्यर्थः। अयञ्च प्रयोगः महाकवेः मागस्य वर्तते वसन् ददर्श इति। एवं रूपेण संग्रहेण लकाराणाम् अर्थविशेषापि उक्ताः। इत्येतावता अस्मिन् पाठे भवद्भिः लकारार्थविषये अनन्तरं कर्मकर्तृविषये च ज्ञातमस्ति विस्तरेण। एवं कर्मकर्तृ लकारार्थविषये यद्यत् अध्यापितं तस्य सर्वस्यापि अधुना सारः भवतां कृते कथ्यते। तेन पुनः श्रवणेन भवतां विषयः स्थिरो भवति चिरञ्च तिष्ठति बुद्धौ। कर्मकर्तृ विषये
इदं वक्तव्यं भवति यदा कर्मणः कर्तृत्वविवक्षा भवति तस्मिन् समये तदानीं कर्तृत्वेन व्यवहारः तत्र क्रियते। ओदनः पच्यते स्वयमेव इति प्रयोगः। एवम् अन्येषामपि कारकाणां तत्र सम्प्रदान अपादान इति कारकद्वयं विहाय अन्येषां कारकाणाम् अधिकरणादीनां यदा कर्तृत्वेन विवक्षा भवति तदानीं तेषां कर्तृत्वेन विवक्षायाः कारणात् कर्तरि प्रयोगः क्रियते। यथा स्थाली पचति, अधिकरणकारकस्य यदा कर्तृत्वेन विवक्षा कथमिदं संगच्छते इत्युक्ते भाष्ये कारके इति सूत्रभाष्ये प्रयोगः वर्तते, तदेव प्रयोगः अत्र प्रमाणं भवति। तत्र उक्तं स्थालीस्थे यत्ने पचिना कथ्यमाने स्थाली स्वतंत्रा, देवदत्तादिव्यापारः तत्र स्वातन्त्र्येण नोच्यते इति कारणात् तस्य अविवक्षा वर्तते इति हेतोः स्थाली पचति इति प्रयोगः। एवमेव काष्ठैः पचति इति प्रयोगः वर्तते। यद्यपि तत्र काष्ठैः पचति इति करणार्थकाः ये काष्ठादिकं यदस्ति करणार्थकं तस्य कर्तृत्वेन विवक्षा क्रियते तदानीं काष्ठैः पचति। यदा काष्ठादिकम् अतीव शुष्कं भवति तदानीं देवदत्तादिनिष्ठ फूत्कारादिव्यापारः यः वर्तते तस्य गौणत्वात् स्वयमेव सम्यक् अभिज्वलति इति कारणात् काष्ठानि पचन्ति इति प्रयोगः क्रियते। अधिकरणविषये स्थाली पचति इति आयातमेव, कर्मणः विषये ओदनः पच्यते स्वयमेव इत्यादि प्रयोगाः, केदारः लूनाति स्वयमेव इत्यादि प्रयोगाः, एते सर्वेपि प्रयोगाः कर्मकर्तृप्रयोगाः इति कथ्यन्ते। एवञ्च तत्तत् विवक्षायाम् अत एव तावत् विवक्षातः कारकाणि भवन्ति इति प्रयोगः क्रियते। अन्यत्रापि तत्र वाक्यपदीयादि ग्रन्थेषु अपि तत्र उदाहरणानि उक्तानि, यथा तत्र अयमस्याम् इयन्तु अस्मात् इति भेदो विवक्षया इति कृत्वा तत्र कारिकायाम् एवमेव उक्तम्। उदाहरणेन स्पष्टं भविष्यति भवतां। यथा रामः सीतायां पुत्रं जनयति, अत्र रामस्य तावत् कर्तृत्वमस्ति। रामसीते पुत्रं जनयतः इति उभयोः कर्तृत्वविवक्षा। सीता रामात् पुत्रं जनयति इति सीतायाः तत्र कर्तृत्वविवक्षा इत्यादि रीत्या यस्य यस्य कारकस्य अस्माकं विवक्षा कर्तृत्वेन अभिहिता नाम वर्तते तदानीं तस्य तस्य कारकस्य कर्तृत्वेन व्यवहारः भवति इति कर्मकर्तृप्रक्रियायाम् अस्माभिः विस्तरेण ज्ञातं। ततः लकारार्थविषये अस्माभिः पाठितमासीत्। तत्र लकारार्थविषये इदं ज्ञातव्यं, दशलकाराः ये उक्ताः केषु केषु अर्थेषु ते लकाराः भवन्ति इति भुवादिप्रकरणे एव सूचितं। यद्यपि तथापि अत्र विशेषार्थे केचन लकाराः भवन्ति, तद्विषये यथा अभिज्ञावचने लृट् इति स्मरसि कृष्णं गोकुले वत्स्यामः गाश्चारयामः इत्यादि रीत्या तत्र उदाहरणे स्पष्टं यद् भूतकालिकः अयं प्रयोगः वर्तते, परन्तु अभिज्ञावचनकारणात् तत्र लृट् लकारः प्रयुक्तः इत्यादि रीत्या तत्र लकारार्थविशेषाः उक्ताः। अनन्तरं धातुसम्बन्धे प्रत्ययाः इत्यत्र वसन्तदर्श इति माघप्रयोगः। अनया रीत्या ये ये लकाराः अर्थविशेषेपि प्रसिद्धार्थेषु वर्तमानाः लकाराः भिन्नेषु अपि अर्थेषु यदा प्रवर्तन्ते तदानीं तेषां व्यवस्था कथं भवति इति अस्मिन् प्रकरणे विस्तरेण निरूपिता आसीत्। एवञ्च भवतां कृते अयम् अन्तिमः पाठः आसीत् तिङन्तप्रकरणस्य। आहत्य भवद्भिः तिङन्तप्रकरणे भुवादिप्रकरणादारभ्य लकारार्थपर्यन्तं यावन्ति प्रकरणानि सन्ति तेषां सर्वेषाम् 8सु पाठेषु अध्ययनं कृतं। तत्रापि अस्मिन् 8मे पाठे अन्तिमे भावकर्म लकारार्थविषये विशिष्य ज्ञातं, सम्यक् गृहीतम्, अवबुद्धम् इति मन्ये। शुभं भूयात्। धन्यवादः।